सीते वरतां सत्यापयन्ति श्रीमां लिखामि। ॐ ह्रीं रं श्रीकारलेखनं करोमि। कनकादेनवं ब्रह्मं पावनं पुलिकारणं स्थापयामि परपेटं जनस्मनाय भक्तितः। ॐ ह्रीं श्रीपीठ स्थापनं करोमि। रंगार चामर सुदर्पण पेठ कुंभा तालक ध्वजा तप निवारक भूषिताग्र वरदस्य नंद जय पाठ पदावली सिंहासने जिन भवन्त महं श्रियामि। विश्वादिशो वीरान्ता जन्मांकित स्थापयाम्य काये भक्तापीठे महोत्सवम। बोलो बोलो बोलो। श्रीं क्लीं ऐं आडं वं वं अं हं सं सं तं तं पं पं झं झं झीं झीं चीं चीं द्रां द्रां द्रीं द्रीं द्रवै द्रवै नवरते भगवते श्रीमते पवित्र जलाभिषेकम् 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 जलाभिषेकम्। द्वितीयं वं वं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं चीं चीं द्रां द्रां द्रीं द्रीं द्रवै द्रवै नवरते भगवते श्रीमते पवित्र जलाभिषेकं करोमि स्वाहा। जलाभिषेकम्। क्लीं ऐं ऐं वं वं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं चीं चीं द्रां द्रां द्रीं द्रीं द्रवै द्रवै नवरते भगवते श्रीमते पवित्र चतुकलशाभिषेकम्। चतु आदिनाथ भगवान का मस्तकाभिषेक। धन्य धन्य बहिलो किया जो आज रहे सिर पे मस्तकाभिषेक महा मस्तिक। ॐ ह्रीं श्रीं क्लीं ऐं रं वं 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 हं हं सं सं तं तं पं पं झं झं झीं झीं चीं चीं द्रां द्रां द्रीं द्रीं द्रवै द्रवै नमो ते भगवती श्रीमती। ॐ ह्रीं ग्लौं भव्य खंड खंड जय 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 पचे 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 पचे। ॐ नमो हरं ह्रीं ह्रीं हं यं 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 सं जां ह्रीं ह्रीं जुं जुं झं झं झीं रां ह्रीं ह्रीं रों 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 रै द्रां द्रीं द्रावै द्रावै नमो ते भगवती श्रीमती। ठे ठे अस्मदम् आचार्य श्री विद्यासागर जी महाराज आरोग्यार्थम परम पूजनीय पक्षमणिमुनि पंग 108 सुधा सागर जी महाराज संग आरोग्यार्थम भवतो। मुनिषी 108 सौम्य सागर जी महाराज के स्वास्थ्य लाभार्थम भवतो। श्री श्री श्रीमान सुरेश जी विनय जी रीना जी श्रिया जी रौनक जी समग्र गंगवाल परिवार मदनगढ़ किशनगढ़ निवासी श्रीमान महेंद्र जी मनीष जी अक्षय जी मयंक जी अमिता जी समस्त परिवार रेवाड़ी सह परिवार श्री श्रीमान अरविंद जी सौरभ जी गौरव जी रिद्धि जी श्रवण जी दीवान जी दिशिता जी अरविंद जी एजेंसी परिवार ललितपुर ताराचंद जी के स्वास्थ्य लाभार्थम भवतो। श्रीमान संजय जी सराफ नमन जी दिशिता जी समस्त सराफ परिवार केंदा भाई जैन और संजय जी हुकुम जी जैन के स्वास्थ्य लाभार्थम भवतो। श्रीमान अखिलेश जी अभिषेक जी जैन कलकत्ता से परिवार शांति के लिए। श्रीमान सिंघवी जी शांता देवी जी नरवर लाल जी अनुराग जी रीना जी चेताली जी आकर्षी जी नयांशी जी मितान जी समस्त परिवार खांद कॉलोनी बांसवाड़ा निवासी श्रीमान सुभाष संजय शुभम जी गुना जी समस्त सिंघवी परिवार साडोरा एमपी शीबाई अजीत जी सह परिवार श्रीमान अक्षय जी प्रियंका जी सुप्रभा जी समस्त परिवार पनागर जबलपुर निवास ने श्रीमती विजया देवी जी स्वर्गीय श्रीमान श्रीपाल जी अजय जी माया जी विजय जी अनिता जी संजय जी मीनाक्षी जी राज जी पान सोन सोम विलासा स्वास्थ्य का जैन राहुल जैन जी जैन जी समस्त कटारी परिवार जयपुर निवास ने श्रीमान सुशील जी सुशीला जी जैन मोदी निवास ने श्रीमती मैना देवी जी विनीत जी वैशाली जी पार्टी जयपुर निवास ने श्रीमान सतपाल जी हरि चासी जी पिपरदिल्ली निवास ने श्रीमान राकेश जी शशि जी गौरव मणिका शरण श्रीमान यादव शरण जैन रिद्धि सिद्धि जन वैशाली नगर जयपुर निवास ने श्रीमान नरेंद्र कुमार सुमति सरोजी अक्षय सुचि साथी सकल पांडे परिवार समारे की सुख समृद्धि व्यवस्था पार्वती तो। श्रीमान कैलाश जी महाराज जी मीनू जी रमेश जी दिशा शुभम यश शिवगा प्रसाद रमेश ठोरिया समस्त परिवार माननीय जगु निवास ने श्रीमान जी सुबीर जी मेहता बॉम्बे सह परिवार से हे समाज सुपास्तिका समाज सुबोलिकर्ता श्रीरास्तु रथिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्व एवं अस्माकं समस्त शांतिकर्ता समस्त सुपास्तिका समस्त बोलिकर्ता कार्य सिद्धार्थम सर्वे निवानार्थम श्रीमद् भगवत सर्वज्ञ परमेशी परम पवित्राय नमो नमः। एवं अस्माकं समस्त शांतिकर्ता श्री शांति भट्टार पाद पद्मदाता सथम श्री बिनादरनस्तु सतम सशिष्य पशिष्य वर्गावदन्तो ओम श्लोक शिवद्वार्यन्तो भगवन्तः सर्ग परम किरणाध्याय अस्माकं समस्त शांतिकर्ता इहावतं च सिद्ध्यन्ति तन्वन्तु सत्यं कायेषु इहावतं च सिद्ध्यन्ति भजदन्तो। ओम नमो देवी भगवती श्रीमते श्रीमद्भाषित श्रीमरत्न ज्योत में प्रभा मंड पड़ताय द्वादश कर सहिताय अनंत सहिताय समश्री ज्ञान लक्ष्मी शोभिताय अष्टतत्व दोषहिताय षष्ठत्वागुण सहिताय परमेश्वरी पवित्राय समय ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोकमय व्याप्ताय अनंत संसार कर मर्दनाय अनंत ज्ञान दर्शन सुखाय त्रिलोक वशकराय सत्य ज्ञानाय सत्यभम निवृत्त प्रभावान मनताय श्री आत्मा शावशाविका भुजत विनाशनाय तात्कम शिराय अजनाय अपवाय एवं अस्माकं समशांतिकर्ता समासुपासिका समासुबलिकर्ता व्याधिं निरन्तो व्याधिं निरन्तो व्याधिं निरन्तो श्री जिनाभिषेक भूषण प्रसादान एवं अस्माकं समशांतिकर्ता सेवानां सारदोष रोग शोक भय पीड़ा विनाशनां भवतु। ओम नमो देवी भगवते बक्षिणा दोष विमर्शनाय जय ज्योतिमति शांतिनाथाय शांतिकराय सर्व विनाशाय सर्वकामत्व विनाशाय शत्रु विनाशनाय सर्वारि शांतिकराय ओम राम ह्रीं राम नमः शिवाय नमः। माम सर्वे शांति करो करो माम सर्व दोष करो करो माम सर्व दोष करो करो स्वाहा। माम कामं रतिकामं बलिकामं क्रोधं पापमयनं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोत्सर्गं सर्वविघ्नं सर्वराजभयं सर्वचोरदुष्टभयं सर्वसर्वसिंहादिभयं सर्वभयं सर्वदोषमविनामं च सर्वमन्त्रं सर्वघातं परघातं च सर्वशूद्रोगं कुष्ठरोगं अक्षिरोगं शिरोरोगं चर्मरोगं च सर्वनर्माणि सर्वगजाद्वारि सर्वशस्यदां फलफलमारि सर्वराष्ट्रमारि सर्वदुर्विनाशाग्नामिमयानि च सर्वविद्यं सर्वोनियं सर्वाभस्मानि एवं अस्माकं समशान्तिकर्ता समस्तुपासकं समस्तवर्गकर्ता सर्वविपन्ममालपदेग्निवाले समस्त परिवारस्य अशोकनुदुःखानि अशोकनुदुःखानि दोषजन्यतामन्दोषिमशीशलशीलदोषान् सर्वदोषजीवदानि नासिंह्यविविधदोषान् सर्वाग्नाविषव्यानि च सर्वे सविश्वादिकदोषान् ससिंहादिकदोषान् पचोक्तकर्माणोच्चाटनविदेशिमोनिवशादिकदोषान् ओम अस्माकं समशान्तिकर्ता समस्तुपासकं समस्तवर्गकर्ता चक्रविकम्पततेजोवाले शौर्वी शान्ति पुरे पुरे सजीवानन्दनं जनानन्दनं भाव्यानन्दनं गोपनानं च करो करो सराजानन्दनं करो करो सग्राम करके करवन दोनों समूहानन्दं करो करो सर्वानन्दनं करो करो स्वाहा। यस्तुतं त्रिलोकेषु व्याधिवासिनां वाजितं आव्यं क्षेमम् आरोग्यं स्वस्तिरस्तु विधीयते शान्तिरस्तु क्षेमस्तु जयोस्तु नित्यमारोग्यमस्तु। एवं अस्माकं समशान्तिकर्ता समस्तुपासकं समस्तवर्गकर्ता सर्वे परममालपदेग्निवाले समस्त परिवारस्य तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु तुलगोसला सदा सन्तु सधर्मशील बिलादुरस्तु। ओम ह्रीं श्रीं क्लीं ऐं नमः शिवाय नमः ओम शांति करो करो स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं नमः शिवाय नमः ओम शांति करो करो स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं नमः शिवाय नमः ओम शांति करो करो स्वाहा। हरिवल्लिविलासिनं सकाशतलीपं धीरं वीरं शरीरं निरपन्तनोच्चकीर्ति सिद्धिं वृद्धिं समृद्धिं पततनामं कान्तिं शान्ति समर्पण शान्तिधरा सबोधिकारां प्रतिपालिकानां यतीं सामने तपोदनानां देशशिराशशिपुरशिराज्ञ करोति शान्ति भगवत्। शांति भगवान जिनेन्द्र। शान्तिकान्तं मुच्चैष्टदं स्थगितभानुकरः प्रतापं मुक्ताबलप्रकरचालिविवदृशोभं प्रख्यापयत्रिजगतं परमेश्वरत्वम्। ॐ ह्रीं रमष्टुप्राप्यहर्मध्ये छत्रत्रय स्थापयामि। मरचारु शोभं विभ्राजते तव वपुः कलिभौतिकान्ता उद्दक्षशाङ्गे शुचिनिर्झर वारिधार मोचैष्टितं स्वर्गिरि रिविषाति कुम्भम्। ॐ ह्रीं पदम् अष्टप्रात्यहार मध्ये चाम्रद्वै स्थापयामि। अक्षत पुष्प चढ़ूय दीप धूप फल लाया हूँ, पद अनर्घ मिल जाए मुझे अर्घ समर्पित करता हूँ। सांगानेर वाले बाबा की प्रतिमा अतिशयकारी है, पाप नसाती संकट हरती दर्शन की बलिहारी है। भक्ति भाव से पूजन करते दीपक ज्योति जलाते हैं, रोते रोते आते हैं जब हंसते हंसते जाते हैं। प्रभु के दर्शन से अब मुझको मम स्वरूप का ज्ञान हुआ, निदत निकाचित कर्म कटे हैं सम्यक दर्शन प्राप्त हुआ। सांगानेर है क्षेत्र सातिशय अतिशयकारी महिमा है, ऋषभ देव का अद्भुत वैभव चतुर्थ काल की प्रतिमा। बोलो जय हो आदिनाथ, बोलो जय जय आदिनाथ, बोलो बोलो जय हो आदिनाथ। ओम ह्रीं श्री एक खजरट महात्स्यकारी देवादिदेव आदि तीर्थंकर आदिनाथ जिनेन्द्राय मूल वेदी में विराजमान सांगानेर वाले बड़े बाबा आपके चरणों में बारंबार नमोस्तु करते हुए जलादि अर्घम निर्वपामिति। सभी।